नमः एतानि वाद्यं अर्घ्यं मुखे आत्मनीय सर्वांगे अस्तानीयं जलं समर्पयामि अथ पयस्नानम् ॐ वयः पृथिव्यां वयोखदिहुपयो दिव्यं दारिक्षेपयो धाः वयद्वदिः प्रदिशः सन्तो मह्यं पयस्नानं समर्पयामि मादेश्वरि गंगादेव्यै नमः पयस्नानं दे सत्योदकस्नानम् ॐ शुद्धबालः सर्वशुद्धबालो मणिबालस्तासुविनाः शेतः शेताक्षो रुणस्ते रुद्राय पशुपतये कर्णाजाम्मा अवलिप्ता रुद्राणमो रूपाः पारजन्याः शुद्धोदकस्थानीयं जलं समर्पयामि मादेश्वरि गंगादेव्यै नमः गन्धाक्षतपुष्पाणिमा ॐ गन्धद्वाराङ्गुलाधरसां नित्यपुष्टां गणेशिणीं ईश्वरीं सर्वभूतानां तामिहो भव्वये श्रिया अक्षण्णमीमदन्तस्सवप्रिया अधोगदा स्तोखदस्वभानवोऽपि प्राणविष्ठयामदि योजानविन्द्रदे हरे ओखदेः प्रतिमोदध्वं पुष्पवदेः प्रशोभरेः यस्वा इव सरिद्वरेर्पेरुधा पारैष्वः काण्डात् काण्डात् प्ररोहन्ते परुखः परुखस्परि देवानो दुर्गे व्रतनुसहस्रेण सुतेन च नमो बिल्मिने जगवदिने च नमो वर्मिने च स्वरोधिने च नमः श्रुताय च द्रुतसेनाय च नमो दुन्दुभ्याय च अनन्याय च इदं विस्फुरवेदग्रामे त्रेधानि दधे पदं समूढमसि अपाक्कुसुरे स्वाहा हिमानि गन्धाक्षतपुष्पाणिन्दुर्वाङ्कुरान् बिल्वपत्राणिं तुलसीदलानिं समर्पयामि मादेश्वरि गंगादेव्यै नमः ॐ हिरिवभोगैः व्रजेति बाहुञ्जाय हेतिं परिबाधमानः हसगणो विश्वात्वयुनानि विद्वान् पुमान् पुमाग्गुसं परिबाधुप्रिसुवतः सिंहोरिव प्राध्वने सुधनासो पादप्रमियः पदयं दिव्वाः ऋतस्य धारा अर्घोणपादिकाष्ठा पिन्दण्डोर्मिभिः पिन्वमानः सौभाग्यद्रव्याणिं सिन्धुना भूषणं समर्पयामि मादेश्वरि गंगादेव्यै नमः नैवेद्यम् ॐ नाभ्यासीदन्तरिक्षगुंसेस्तोर्देवो क्षमवर्ततापद्याम्भो मर्दिशः श्रोत्रार्थथा लोकाम् अकल्पयन् नैवेद्यं निवेदयामि निवेद्यां देवं प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ व्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ब्रह्मणे नमः मध्यमध्यपाणिमुत्तरापोषणं जलं समर्पयामि हस्तौ प्रक्षालन हारारतिक्यं ज्वालामालिन्यै नमः ह्रीं नमः सर्वोपचारार्थे गन्धाक्षतपुष्पाणिं समर्पयामि ज्वालाकलालमत्युग्रं वदेशासुरसूदन त्रिशूलं पातनो भीतिर्भद्रकालिं नमोऽस्तु ते ॐ इदग्गुं हविः प्रजननं मे अस्तु दशवीरग्गुं